नमस्कारः। मणिका संस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे स्वागतम्। द्वादशस्य अभ्यासस्य द्वितीये भागे भवतां स्वागतम्। अस्मिन् भागे अपि वयं तृतीया विभक्तिं पठिष्यामः। एतत् चित्रं ध्यानेन पश्यन्तु। सरः पङ्कजैः विभाति। पङ्कजैः विना सरः न विभाति। सरः शोभां प्राप्नोति। सरः कैः शोभां प्राप्नोति? सरः पङ्कजैः शोभां प्राप्नोति। पङ्कजाः अत्र करणानि सन्ति, अतः पङ्कजैः इति तृतीया विभक्तिः अस्ति। पङ्कजैः विना सरः न विभाति, अर्थात् सरसि यदि कमलानि न भवन्ति तर्हि सरः शोभां न प्राप्नोति। वाक्ये विना इति अव्ययम् अस्ति। विना इति अव्ययस्य योगे अपि तृतीया विभक्तिः भवति। अतः एव पङ्कजैः इत्यत्र तृतीया विभक्तिः अस्ति। एवमेव अग्रिमाणि चित्राणि दृष्ट्वा रिक्तस्थानानां पूर्तिं कुर्वन्तु। निशाचन्द्रेण। रिक्तस्थाने किं पदं पूरयामः? आम्, उत्तमम्। अत्र विभाति इति क्रियापदं पूरयामः। निशा चन्द्रेण विभाति इति वाक्यं भवति। अत्र चन्द्रः करणं भवति, अतः चन्द्रेण इति तृतीया विभक्तेः प्रयोगः भवति। द्वितीयं वाक्यम् अस्ति निशा विना न विभाति। वाक्ये विना इति अव्ययम् अस्ति किल? तस्य योगी तृतीया विभक्तिः भवति खलु? अतः रिक्तस्थाने तृतीया विभक्तेः एव किमपि पदं पूरणीयं भविष्यति। आम्, सम्यक्। चन्द्रेण इति पदं पूरयामः। वाक्यं भवति निशा चन्द्रेण विना न विभाति। अधुना तृतीये वाक्ये प्रश्नः अस्ति। नभः कैः विभाति? चित्रं दृष्ट्वा एतस्य किमुत्तरं भवन्तः वदन्ति? उत्तमम्। नभः नक्षत्रैः विभाति। नक्षत्रैः इति पदे करणे तृतीया अस्ति। अधुना अहं पृच्छामि यत् नभः कैः विना न विभाति? तर्हि एतस्य उत्तरं किं भवेत्? आम्, सम्यक्। नभः नक्षत्रैः विना न विभाति। अत्रापि विना इति अव्ययम् अस्ति, अतः तस्य योगे तृतीया विभक्तिः भवति। नक्षत्रैः इति तृतीया विभक्तेः बहुवचनम् अस्ति। अग्रिमं वाक्यं पश्यन्तु। बालकः विभाति। बालकः कया विभाति? आम्, साधु। बालकः विद्यया विभाति। इदानीम् अहम् एवं पृच्छामि, कया हीनः बालकः न विभाति? तर्हि एतस्य किमुत्तरं भवेत्? आम्, समीचीनम्। विद्यया हीनः बालकः न विभाति। हीनशब्दस्य योगे तृतीया विभक्तिः भवति। वाक्ये वयं पश्यामः यत् हीनः इति शब्दः अस्ति, अतः विद्यया इति पदे तृतीया विभक्तिः अस्ति। अग्रिमस्य रिक्तस्थानस्य पूर्तिं कुर्वन्तु। हस्तः विभाति। हस्तस्य शोभा
कथं भवितुमर्हति? आम्, सम्यक्। हस्तः दानेन विभाति। दानम् अत्र करणम् अस्ति। अतः दानेन इति तृतीया विभक्तिः अस्ति। एकं वाक्यम् इतोपि पश्यन्तु। कर्णः विभाति, न तु कुण्डलेन। अत्र रिक्तस्थाने श्रुतेन इति पदं पूरयामः। कर्णः श्रुतेन विभाति, न तु कुण्डलेन इति वाक्यं भवति। अत्र श्रुतम् इति करणम् अस्ति। अतः तृतीया विभक्तिः अस्ति। एवं प्रकारेण वयं पठितवन्तः यत् हीना, हीनः इति शब्दद्वयस्य योगे अपि तृतीया विभक्तिः भवति। अग्रिमं चित्रं पश्यन्तु। छात्रः स्यूतं धारयति। अधुना एकं प्रश्नं पृच्छामि। कथं ज्ञायते अयं छात्रः? आम्, उत्तमम्। स्यूतेन ज्ञायते अयं छात्रः। अभिप्रायः एषः अस्ति यत् कथं ज्ञायते इति प्रश्नस्य उत्तरे तृतीया विभक्तिः भवति। यथा उपरि प्रश्नः कृतः अस्ति यत् कथं ज्ञायते अयं छात्रः अस्ति? तदा वयं छात्रे विद्यमानं किमपि लक्षणं पश्यामः। छात्रः स्यूतं धारयति इति वयं पश्यामः, जानीमः। अतः तृतीयां विभक्तिम् उपयुज्य उत्तरं दद्मः। स्यूतेन ज्ञायते अयं छात्रः इति वाक्यं भवति। अग्रिमं चित्रं पश्यन्तु। देवालयः अस्ति। देवालयः ध्वजं धारयति। कथं ज्ञायते अयं देवालयः? आम्, सम्यक्। ध्वजेन ज्ञायते अयं देवालयः अस्ति। अत्रापि कथं ज्ञायते इति प्रश्नः अस्ति। अतः उत्तरे ध्वजेन इति पदे तृतीया विभक्तिः अस्ति। यतः ध्वजं दृष्ट्वा दूरात् एव अस्माकं मनसि चिन्तनं भवति यत् अवश्यम् अत्र देवालयः अस्ति। अग्रिमं चित्रं पश्यन्तु। विद्यालयः अस्ति। विद्यालये छात्राः प्रार्थनां कुर्वन्ति। कथं ज्ञायते अयं विद्यालयः अस्ति इति? सम्यक्। प्रार्थनया ज्ञायते यत् अयं विद्यालयः अस्ति। अत्रापि कथं ज्ञायते इति प्रश्नः अस्ति। अतः प्रार्थनया इति तृतीया विभक्तेः प्रयोगं कृत्वा उत्तरं लिखामः। अग्रिमे चित्रे वयं पश्यामः यत् सैनिकः शस्त्रं धारयति। कथं ज्ञायते अयं सैनिकः? आम्, उत्तमम्। शस्त्रेण ज्ञायते यत् अयं सैनिकः अस्ति इति। अत्रापि कथं ज्ञायते इति प्रश्नः कृतः। अतः तस्य उत्तरं दातुं तृतीया विभक्तेः प्रयोगः कृतः अस्ति। एवं प्रकारेण कथं ज्ञायते इति लक्षणे अपि तृतीया विभक्तिः भवति इति वयं पठितवन्तः। इदानीं ध्यानेन चित्रं दृष्ट्वा अधोलिखितानि वाक्यानि पश्यन्तु। अयं पुस्तकालयः। अध्यापकः छात्रान् वदति, अलं वार्तालापेन। अर्थात् अत्र पुस्तकालयः अस्ति, अतः वार्तालापः न कर्तव्यः। अलम् इति अव्ययम् अस्ति। एतस्य अव्ययस्य योगे तृतीया विभक्तिः भवति। वाक्ये वयं पश्यामः यत् वार्तालापेन इति पदे तृतीया विभक्तिः अस्ति। अत्र कानिचन वाक्यानि सन्ति। एतेषु रिक्तस्थानानां पूर्तिं करणीया। रिक्तस्थाने यानि पदानि पूरणीयानि सन्ति
तेषां मूलशब्दाः कोष्टकेषु लिखिताः सन्ति। यथा अयं देवालयः, अलम्। वाक्ये अलम् इति अव्ययम् अस्ति खलु, अतः तृतीयाविभक्तेः पदं रिक्तस्थाने पूरयामः। कोलाहल इति शब्दस्य तृतीयाविभक्तौ एकवचने किं पदं भवति? आम्, सम्यक्, कोलाहलेन इति पदं भवति। अयं देवालयः अलं कोलाहलेन इति वाक्यं भवति। अग्रिमं वाक्यम् अस्ति अयं मार्गः, अलम्। वाक्ये अलम् इति अव्ययम् अस्ति, अतः कलह इति शब्दस्य तृतीयाविभक्तेः क्रियापदं रिक्तस्थाने पूरयामः। अयं मार्गः अलं कलहेन इति वाक्यं भवति। अर्थात् अयं मार्गः अस्ति, अत्र कलहः न कर्तव्यः। अग्रे अस्ति एतत् सरः, अलम्। अत्रापि वाक्ये अलम् इति अव्ययम् अस्ति, अतः अवगाहनेन इति तृतीयाविभक्तेः पदं पूरयामः। एतत् सरः अलम् अवगाहनेन इति वाक्यं भवति। वाक्यस्य अभिप्रायः अस्ति यत् अत्र सरः अस्ति, अतः अत्र स्नानं न कर्तव्यम्। अग्रिमं वाक्यम् अस्ति एषा वाटिका, अलम्। पुष्पत्रोटनशब्दस्य तृतीया एकवचने पुष्पत्रोटनेन इति पदं भवति। एषा वाटिका अलं पुष्पत्रोटनेन इति वाक्यं भवति। अर्थात् वाटिकायां पुष्पाणां त्रोटनं न कर्तव्यम्। वाक्ये अलम् इति अव्ययम् अस्ति, अतः तृतीयाविभक्तेः प्रयोगः कृतः अस्ति। अग्रे वाक्यम् अस्ति एषः चिकित्सालयः, अलम् उच्चैः। हसन इति शब्दस्य तृतीयाविभक्तौ हसनेन इति पदं भवति। एषः चिकित्सालयः अलम् उच्चैः हसनेन इति वाक्यं भवति। अर्थात् चिकित्सालये हसनं न कर्तव्यम्। वाक्ये अलम् इति अव्ययम् अस्ति, अतः तृतीयाविभक्तेः प्रयोगः कृतः अस्ति। अन्तिमं वाक्यम् अस्ति इयं गङ्गानदी, अलम्। अत्र अवकरक्षेपणेन इति पदं पूरयामः। इयं गङ्गानदी अलम् अवकरक्षेपणेन इति वाक्यं भवति। अर्थात् गङ्गायाम् अवकरः न क्षेपणीयः। वाक्ये अलम् इति अव्ययम् अस्ति, अतः तृतीयाविभक्तेः प्रयोगः कृतः अस्ति। एवं च अलम् इति शब्दस्य योगे अपि तृतीयाविभक्तिः भवति इति वयं ज्ञातवन्तः। एवं प्रकारेण केषाञ्चित् विशिष्टशब्दानां योगे तृतीयाविभक्तिः भवति इति वयम् अस्मिन् भागे पठितवन्तः। अग्रिमे भागे तृतीयाविभक्तिविषये इतोपि ज्ञातव्यम् अस्ति। द्वादशस्य अभ्यासस्य द्वितीयः भागः अत्र समाप्तः भवति। अग्रिमे भागे पुनः मिलामः। धन्यवादः।